Hare Krishna, everyone. Now I will be reciting Patanjali Yoga Sutra, chapter 4, called as Kaivalya Padaha. Listen attentively. Om Shri Patanjali Mahamunaye Namaha. अथ कैवल्यपादः सूत्र 1 जन्म औषधि मंत्र तपस्समाधिजा सिद्धयः जात्यंतर परिणाम प्रकृत्या पुरात् निमित्तम् अप्रयोजकं प्रकृतीनां वर्णभेद तु ततः क्षेत्रिकवत् निर्माणचित्तानि अस्मिता मात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तम् एकम् अनेकेषाम् तत्र ध्यानजम् अनाशयम् कर्म अशुक्ल अकृष्णं योगिन त्रिविधम् इतरेषाम् तद्विपाक अनुगुणानाम् एव अभिव्यक्तिवासनानाम् जाति देश काल व्यवहितानाम् अपि आनन्तर्यं स्मृति संस्कारयो एकरूपत्वात् तासाम् अनादित्वं च आशिष नित्यत्वात्। सूत्र 11 हेतुफल आश्रय आलम्बनै संगृहीतत्वात् येषाम् अभावे तत् अभावः अतीत अनागतं स्वरूपत अस्ति अद्वभेदात् धर्माणाम् ते व्यक्त सूक्ष्मा गुणात्मानः परिणाम एकत्वात् वस्तुतत्वम् वस्तु साम्ये चित्तभेदात् तयो विभक्तपन्थाः न च एकचित्ततन्त्रं चेत् वस्तु तत् अप्रमाणकं तदा किं स्यात् तदुपराग अपेक्षित्वात् चित्तस्य वस्तु ज्ञात अज्ञातम् सदा ज्ञाता चित्तवृत्तय तत्प्रभो पुरुषस्य अपरिणामित्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये च उभय अनवधारणम् चित्त अंतरदृश्ये बुद्धि अतिप्रसंग स्मृति संकरश्च चिते अप्रतिसंक्रमायात् तत् आकार आपत्तौ स्वबुद्धि संवेदनम्। सूत्र 23 दृश्य उपरक्तं चित्तं सर्वार्थम् तत् असंख्येय वासनाभिचित्रम् अपि परार्थं संहत्यकारित्वात् विशेषदर्शिन आत्मभाव भावना निवृत्तिः तदा विवेकनिम्नं कैवल्य प्राग्भारं चित्तम् तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानं येषां क्लेशवत् उक्तम्
प्रसङ्ख्याने अपि अकुसीदस्य सर्वथा विवेकख्याते धर्ममेघसमाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्व आवरणमलापेतस्य ज्ञानस्य आनन्त्यात् ज्ञेयम् अल्पम् ततः कृतार्थानां परिणामक्रमसमाप्तिगुणानाम् क्षणप्रतियोगी परिणाम अपरान्तनिर्ग्राह्य क्रमः सूत्र 34 पुरुषार्थशून्यानां गुणानां प्रतिप्रसव कैवल्यं स्वरूपप्रतिष्ठा वाचितिशक्ति इति कैवल्यपादः। ओम श्री पतंजलि